वाजश्च मे प्रसवश्च मे प्रयदिश्च मे प्रसीदिश्च मे धीदिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्तं माम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्तं माम् ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थीनि च मे परोगुखि च मे शरीराणि च म आयुश्च मे जरा च मे यज्ञेन कल्पन्तं माम् ज्येष्ठं च म आधिपत्यं च